त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णु परिपालकः त्वं शिवः शिवतोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतः प्रकृतिश्च प्राकृतः प्रकृतिः परः रूपविधाता त्वं भक्तानां ध्यानहेतवेषु रूपेपु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजन आधारः सर्वतेजसां सोमस्त्वं ससपाता सततं शीतर्ष्मिणा वायुस्त्वं वरुणस्त्वं च विद्वाश्च विदुषां गुरुः मृत्युञ्जयो मृत्यु मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारकः विदुषां च नकस्त्वं च विद्वाश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागादिदेवी त्वं तत्कर्ता तत्कुरुः स्वयं अहो सरस्वती बीजकस्त्वां स्तोतुमिहेश्वर इत्येव मुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्र वासतमादोऽपि जावरुणीः कृशाचिव Love.